ओम नमः नारद उवाच प्रणम्य शिरसा देवं गौरी पुत्रं विनायकं भक्तावासं स्मरिं नित्यं मायुः कामार्थसिद्धये वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् लभते धनम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गति गणपति स्तोत्रम् फलम् लभे श्रीनारदपुराणे सङ्कष्टनाशनम् नाम श्रीगणपतिस्तोत्रम् सम्पूर्णम्।